स्वाध्यायः परमं तपः। नमो नमः। भाषाप्रवेशपुस्तकस्य 41तमे पाठे अहं भाविन् पाठकः भवतां हार्दं स्वागतं करोमि। अद्य वयं तृतीया विभक्तिं पठिष्यामः। अत्र कानिचन चित्राणि क्रमेण आगच्छन्ति, कृपया ध्यानेन पश्यन्तु। बालः ताडयति, दण्डः दण्डेन, बालः दण्डेन ताडयति। बालकः चषकेण पिबति, चषकः चषकेण। सा हस्तेन भोजनं करोति, हस्तः हस्तेन। बालिका कन्दुकेन क्रीडति, कन्दुकः कन्दुकेन। इदानीं प्रश्नः अस्ति, बालः केन ताडयति? बालः दण्डेन ताडयति। बालः केन पिबति? बालः चषकेन पिबति। सा केन भोजनं करोति? सा हस्तेन भोजनं करोति। तथैव बालिका केन क्रीडति? बालिका कन्दुकेन क्रीडति। तो इस तरह क्रिया की पूर्ति के लिए हम जिस साधन का प्रयोग करते हैं उसकी तृतीया विभक्ति होती है। और उदाहरण देखें, युवकः, युवकः हस्तेन ददाति। युवकः केन ददाति? युवकः हस्तेन ददाति। युवकः दन्तकूर्चेण दन्तधावनं करोति। युवकः फेनकेन स्नानं करोति। केन स्नानं करोति? फेनकेन। फेनक के द्वारा, दंतकूर्च के द्वारा, हाथ से के द्वारा। उस अर्थ में हम तृतीया विभक्ति का प्रयोग करते हैं। युवकः वाहनेन गच्छति, युवकः कन्दुकेन क्रीडति, युवकः उपनेत्रेण पश्यति, अहम उपनेत्रेण पश्यामि। इस तरह से हम मौलिक वाक्यों की रचना करें। इदानीम् अन्यानि चित्राणि पश्यन्तु। सः छुरिकया कर्तयति। कया कर्तयति? छुरिकया कर्तयति। छुरिका छुरिकया। तथैव युवकः गच्छति। युवकः केन माध्यमेन गच्छति? गमनक्रियायाः साधनं किं? द्विचक्रिका। युवकः द्विचक्रिकया गच्छति। सा नौकां करोति। वह नौका बनाती है। किससे? पत्रिका से। सा पत्रिकया नौकां करोति। तथैव बालिका नासिकया जिघ्रति। नासिका नासिकया। अधुना अन्यानि उदाहरणानि पश्यामः। द्विचक्रिका द्विचक्रिकया। युवकः द्विचक्रिकया गच्छति। युवकः मापिकया मापयति। युवकः नासिकया जिघ्रति। युवकः स्थालिकया आनयति। युवकः कया भोजनम् आनयति? युवकः स्थालिकया भोजनम् आनयति। युवकः मालया अलङ्करोति। युवकः शीलया भवनं निर्माति। तथैव अन्यानि चित्राणि पश्यामः। पश्यतु, सुंदरी बालिका, बालिका जलं पिबति। बालिका
कथं जलं पिबति? बालिका कूप्या जलं पिबति। कूपी कूप्या, बालिका कूप्या जलं पिबति। तथैव एषा चित्रं लिखति। एषा कया चित्रं लिखति? एषा अंकन्या चित्रं लिखति। सः जलं नयति। सः द्रोण्या जलं नयति। द्रोणी द्रोण्या। तथैव सः लेखन्या लेखं लिखति। अग्रे अभ्यासं कुर्मः। कर्तरी। एषः युवकः कर्तर्या कागदं कर्तयति। युवकः दर्व्या भोजनं परिवेशयति। युवकः अंगुल्या भवनं दर्शयति। युवकः दूरवाण्या वार्तालापं शृणोति। युवकः मार्जन्या गृहं मार्जयति। युवकः सम्मार्जन्या मार्जयति। वयं तृतीयाविभक्तेः एकवचनस्य अभ्यासं कृतवन्तः। अधुना वयं तृतीयाविभक्तेः एकवचनस्य, द्विवचनस्य, बहुवचनस्य च मिलित्वा अभ्यासं करिष्यामः। यथा अकारान्त पुल्लिङ्ग देवशब्दः, देवेन देवाभ्यां देवैः। तथैव हस्तशब्दस्य भवन्तः चिन्तयन्तु, वदन्तु च। उत्तमं। हस्तेन हस्ताभ्यां हस्तैः। स्यूतेन स्यूताभ्यां स्यूतैः। इसी तरह प्रकोष्ठ, बालक, ग्राम, हस्त, वन, विद्यालय, वृक्ष, ऐसे अकारांत पुल्लिंग शब्दों को लेकर हम तृतीय विभक्ति का अभ्यास करें। अधुना अकारांत नपुंसकलिंग वनशब्दः, वनेन वनाभ्यां वनैः। तथैव गृहेण गृहाभ्यां गृहैः। मुखेन मुखाभ्यां मुखैः। तृतीय विभक्ति एक वचन में कुछ स्थानों पर नकार का णकार हो जाता है। जहाँ पर पूर्व वर्णों में र अथवा श वर्ण आता है, वहाँ पर कुछ नियमों के अनुसार नकार होगा। इसलिए ऐसे शब्दों को हम ध्यान में रखेंगे, जैसे नगरेण। ह्रस्व इकारांत पुल्लिंग कवि शब्दः, कवि, कविना, कविभ्यां, कविभिः। तथैव अग्निना, अग्निभ्यां, अग्निभिः। ध्वनिना, ध्वनिभ्यां, ध्वनिभिः। ह्रस्वौकारांत पुल्लिंग गुरु शब्दः, गुरुणा, गुरुभ्यां, गुरुभिः। तरु शब्द का आप बताओगे? उत्तमम। तरुणा, तरुभ्यां, तरुभिः। बाहु शब्द का बाहुना, बाहुभ्यां, बाहुभिः। ऋकारांत पुल्लिंग नेत्रु शब्दः, नेत्रा, नेतृभ्यां, नेतृभिः। पितृ शब्द से किं भविष्यति? समीचीनम्। पित्रा, यथा नेत्रा तथैव पित्रा। नेत्रा, नेतृभ्यां, नेतृभिः। पित्रा, पितृभ्यां, पितृभिः। उकारांत नपुंसकलिंग वस्तु शब्दः, वस्तुना, वस्तुभ्यां, वस्तुभिः। अग्रे गच्छामः। स्त्रीलिंग शब्दानां रूपाणि पश्यामः। आकारांत स्त्रीलिंग माला शब्दः, मालया, मालाभ्यां, मालाभिः। तथैव पत्रिका शब्दस्य किं भविष्यति? पत्रिकया, पत्रिकाभ्यां, पत्रिकाभिः। बाला, बालया, बालाभ्यां, बालाभिः। ह्रस्व इकारांत स्त्रीलिंग मति शब्दः, मत्या, मतिभ्यां, मतिभिः। तथैव तिथि शब्दस्य तिथ्या, तिथिभ्यां, तिथिभिः। दीर्घ इकारांत स्त्रीलिंग देवी शब्दः, देव्या, देवीभ्यां, देवीभिः। लेखनी शब्दस्य किं भविष्यन्ति? लेखन्या, लेखनीभ्यां,
लेखनीभ्यः। ऋकारान्त स्त्रीलिंग मातृशब्दः मात्रा मातृभ्यां मातृभिः। ह्रस्व उकारान्त स्त्रीलिंग धेनु शब्दः धेन्वा धेनुभ्यां धेनुभिः। दीर्घ उकारान्त स्त्रीलिंग वधू शब्दः वध्वा वधूभ्यां वधूभिः। इदानीम् एकम् अभ्यासं कुर्मः। तृतीयविभक्तिरूपैः रिक्तस्थानं पूरयन्तु। युवकः लिखति, युवकः आनयति। युवकः कथं लिखति, केन लिखति। युवकः हस्तेन लिखति। युवकः घटेन जलम् आनयति। युवकः कर्णेन शृणोति। तो थोड़ी सी अशुद्धि हो जाएगी। क्यों? क्योंकि हम दो कानों से सुनते हैं, अतः यहाँ पर हम द्विवचन का प्रयोग करेंगे। कर्णौ, कर्णाभ्याम। हमने रूपों का अभ्यास किया हुआ है। कर्णेन कर्णाभ्याम कर्णैः, देवेन देवाभ्यां देवैः। अतः अत्र युवकः कर्णाभ्यां शृणोति। युवकः पादौ, हम दो पैरों से चलते हैं, युवक भी दो पैरों से चलता है। युवकः पादाभ्यां चलति। युवकः पुष्पैः पूजां करोति। एक पुष्प से नहीं, अनेक पुष्पों से पूजा कर रहा है, अतः युवकः पुष्पैः पूजां करोति। तथैव इदानीं स्वयमेव वाक्यानि रचयन्तु। यथा जनाः दीपैः पूजां कुर्वन्ति। वयं नेत्राभ्यां पश्यामः। सेविका सम्मार्जन्या स्वच्छं करोति। भीमः गदया युद्धं करोति। इदानीं कोष्ठके दत्तानां पदानां प्रयोगं कृत्वा यथायोग्यं यथा उचितं तृतीयाविभक्तिरूपं प्रयुज्य वाक्यं पूरयन्तु। अश्वाः पादैः धावन्ति। यहाँ पर पादाभ्याम नहीं आएगा क्योंकि चार पैर होते हैं, इसलिए अश्वाः पादैः धावन्ति। तथैव वयं वदामः। वयं केन वदामः? वयं मुखेन वदामः। भीमः दुर्योधनः च। अत्र शब्दः अस्ति गदे। गदे अर्थात द्विवचनं। गदा गदे गदाः। अतः वयं तृतीयाविभक्तेः द्विवचनस्य रूपं स्वीकरिष्यामः। भीमः दुर्योधनः च गदया युद्धं कृतवन्तौ। मित्राणि, अनेन प्रकारेण वयं अवशिष्टानां वाक्यानाम् अभ्यासं कुर्मः, अपि च नूतनानि वाक्यानि अपि रचयामः। अत्र विभागद्वयम् अस्ति, कविभागः खविभागः च। खविभागे तस्य शब्दस्य तृतीयाविभक्तेः रूपद्वयं दत्तम् अस्ति। तयोः उचितं रूपं चित्वा रिक्तस्थाने लिखन्तु। यथा कविभागे शब्दः अस्ति चषकौ। खविभागे अष्टमं पश्यन्तु, चषकेण चषकाभ्याम। इन दोनों में से हम किसका चयन करेंगे? तो उसके लिए हम क विभाग देखेंगे। चषकौ इति द्विवचनस्य रूपम् अस्ति, अतः ख विभागे अष्टमे द्विवचनस्य रूपं किम् अस्ति इति वयं पश्यामः। चषकेण एकवचनस्य रूपम् अस्ति, चषकाभ्यां द्विवचनस्य रूपम् अस्ति। अतः प्रथमाविभक्ति द्विवचनं तेन सह चतुर्थीविभक्ति द्विवचनम्। एवमेव अस्माभिः योजनीयम् अस्ति। अधुना वयं सर्वनाम पदानाम् अभ्यासं कुर्मः। एतत् सर्वनाम्नः पुल्लिङ्गे नपुंसकलिङ्गे च एतेन एताभ्याम् एतैः, स्त्रीलिङ्गे एतया एताभ्याम् एताभिः। तत्सर्वनाम्नः पुल्लिङ्गे नपुंसकलिङ्गे च तेन ताभ्यां तैः, स्त्रीलिङ्गे तया ताभ्यां ताभिः।
किं सर्वनाम्नः पुल्लिंगे नपुंसकलिंगे च केन काभ्यां कैः स्त्रीलिंगे कया काभ्यां काभिः। अधुना वयं सर्वनाम शब्दानाम् अभ्यासं करिष्यामः। यथा भवत् एतस्य पुल्लिंगे तृतीया विभक्तेः रूपाणि भविष्यन्ति भवता भवद्भ्यां भवद्भिः। आपसे आपके द्वारा आप दोनों के द्वारा आप सबके द्वारा। तथैव स्त्रीलिंगे भवत्या भवतीभ्यां भवतीभिः। सर्व एतस्य पुल्लिंगे नपुंसकलिंगे च सर्वेण सर्वाभ्यां सर्वैः। स्त्रीलिंगे सर्वया सर्वाभ्यां सर्वाभिः। अस्मत् सर्वनाम्नः मया आवाभ्याम् अस्माभिः। युष्मत् सर्वनाम्नः त्वया युवाभ्यां युष्माभिः। अधुना वयं विशेषम् अभ्यासं कुर्मः। अधुना वयम् एतस्मिन् अभ्यासे प्रश्ननिर्माणं कुर्मः। कः केन कार्यं करोति इति। यथा शिक्षकः सुधाखण्डेन लिखति। केन लिखति? सुधाखण्डेन लिखति। अतः प्रश्नः भवति शिक्षकः केन लिखति। हमने पहले किम सर्वनाम के रूप देख लिए हैं, उसका प्रयोग इस अभ्यास में हम करेंगे। छात्रः हस्ताभ्यां प्रणमन्ति। छात्राः हस्ताभ्यां प्रणमन्ति। छात्राः काभ्यां प्रणमन्ति। युवकाः गट्या समयं जानन्ति। युवकाः कया समयं जानन्ति। वैज्ञानिकः सूक्ष्मदर्शकेन पश्यति। वैज्ञानिकः केन पश्यति। एवमेव अन्येषां वाक्यानां वयम् अभ्यासं कुर्मः, प्रश्ननिर्माणं च कुर्मः। अधुना विशेषप्रयोगं वयं पठामः। सहयोगे तृतीया विभक्तिः भवति। सह अर्थात साथ। किसके साथ? तो जो व्यक्ति अथवा वस्तु है उसकी हम तृतीया विभक्ति लगाते हैं। यथा लक्ष्मणः गच्छति, रामः गच्छति। लक्ष्मणः केन सह गच्छति? लक्ष्मणः रामेण सह गच्छति। रामः रामेण। पिता क्रीडति। पिता केन सह क्रीडति? पिता पुत्रेण सह क्रीडति। सा सख्या सह संभाषणं करोति। सा केन सह संभाषणं करोति? यहाँ पर अशुद्ध हो जाएगा, केन नहीं आएगा। क्यों? क्योंकि सख्या वो सखी का तृतीया विभक्ति का रूप है। अतः यहाँ स्त्रीलिंग में किम सर्वनाम का रूप लेना पड़ेगा। सा कया सह संभाषणं करोति। तथैव सा भगिन्या सह चित्रं पश्यति। तो यहाँ पर फिर से ध्यान रखेंगे, भगिनी भगिन्या, सह कया सह चित्रं पश्यति, भगिन्या सह। सह इत्यस्य विशेषम् अभ्यासं वयं कुर्मः। भवन्तः स्वयमेव वाक्यानि रचयन्तु। उत्तमं। राजेशः मनीषेण सह पठति। भगिनी अनुजेन सह नृत्यति। पिता पुत्र्या सह क्रीडति। अनुजः भगिन्या सह खादति। इस प्रकार से हम अनेक उदाहरणों की रचना कर सकते हैं। अधुना कोष्ठके दत्तस्य शब्दस्य प्रयोगं कृत्वा वयं वाक्यनिर्माणं कुर्मः। सीता रामेण सह वनं गच्छति। द्वितीयम् उदाहरणं, बालकः अहं बालकेन सह क्रीडामि।
सह मित्रेण सह पठति। त्वं मया सह चल। राजा मुनिना सह वार्तालापं करोति। वयं भवता सह भ्रमामः। तथैव पित्रा सह, केन सह, कंसेन सह, रोटिकया सह, भगिन्या सह, पार्वत्या सह। इस प्रकार से हम अभ्यास करेंगे। अधुना एतत् सम्भाषणम् उच्चैः पठन्तु। अभिषेकः वदति, गणेश त्वं प्रतिदिनं किं किं करोषि? गणेशः प्रत्युत्तरं ददाति, अहं प्रातः मित्रेण सह भ्रमामि, अनन्तरं पित्रा सह योगासनं करोमि, 9 भगिन्या सह पठामि, 10 मित्रैः सह विद्यालयं गच्छामि। माता वदति, गणेश त्वया सह कः अस्ति? गणेशः प्रत्युत्तरं ददाति, मातः मया सह अभिषेकः अस्ति। माता वदति, आगच्छतु अभिषेक, अस्माभिः सह भोजनं करोतु। अभिषेकः उत्तमः बालकः। सः वदति, मम अद्य उपवासः अस्ति। माता, एवं चेत् दुग्धेन सह फलं स्वीकरोतु। नन्दिनी वदति, मातः मम कृते शाकं मास्तु, अहं रोटिकया सह गुडं स्वीकरोमि। माता वदति, गणेश ओदनेन सह दधि इच्छति किम्? गणेशः उत्तरं ददाति, मास्तु, अनन्तरं दध्ना सह शर्करां मेलयित्वा खादामि। मूलशब्द दधि। ध्यानेन पठन्तु। दधि तृतीया विभक्ति एकवचन, दध्ना। अभिषेकः, अस्तु अहं गच्छामि। सर्वे अस्तु पुनः मिलामः। एतस्मिन् संवादे भवन्तः द्रष्टुं शक्नुवन्ति यत् मित्रेण सह, पित्रा सह, मित्रैः सह, भगिन्या सह, ऐसे शुरू करके दध्ना सह। एवं एतस्मिन् संवादे सह इत्यस्य विशेषप्रयोगः दृष्टः अस्ति अस्माभिः। यथा सहयोगे तृतीया भवति तथैव विना योगे अपि तृतीया विभक्तिः भवति। परन्तु विना योगे द्वितीया विभक्तिः अपि भवति, पंचमी विभक्तिः अपि भवति। अत्र वयं केवलं विना योगे तृतीया विभक्तिः अभ्यासं करिष्यामः। मीनः न जीवति। मीनः जलेन विना न जीवति। मीनः केन विना न जीवति? मीनः जलेन विना न जीवति। वाहनं तैलेन विना न चलति। तैलं तैलेन। वाहनं केन विना न चलति? तैलेन विना न चलति। माता भोजनं न करोति। माता एकाकिनी भोजनं न करोति। माता पुत्रेण विना भोजनं न करोति। पुत्रः पुत्रेण। माता केन विना भोजनं न करोति? माता पुत्रेण विना भोजनं न करोति। शुद्धवायुः आवश्यकः। वृक्षेभ्यः वयं शुद्धवायुं प्राप्नुमः। अतः वृक्षः आवश्यकः मानवजीवनाय। मानवः वृक्षेण विना न जीवति। वृक्षः वृक्षेण। एवमेव अग्रिमम् अभ्यासं करिष्यामः। सूर्येण विना प्रकाशः न भवति। प्रकाशस्य स्रोतः अस्ति सूर्यः। अहं मित्रेण विना विपणिं गच्छामि। घट्या विना समयस्य ज्ञानं न भवति। फेनकेन विना वस्त्रस्य मालिन्यं न गच्छति। रामः भरतशत्रुघ्नाभ्यां विना वनं गतवान्। वेदैः विना भारतस्य प्रसिद्धिः नास्ति। एतेन प्रकारेण अन्येषां वाक्यानाम् अपि अभ्यासं कुर्वन्तु, उच्चैः पठन्तु, अवगच्छन्तु च। एतस्मिन् अभ्यासे वयं
कोष्ठके दत्तानां शब्दानां प्रयोगं कृत्वा वाक्यानि रचयिष्यामः। यथा बालः दुग्धेन विना भोजनं न करोति, लक्ष्मणः उर्मिलया विना वनं गतवान्, भोजनं लवणेन विना रुचिकरं न भवति, वृद्धः दंडेन विना न चलति, सः मया विना कुत्रापि न गच्छति। इस प्रकार से शब्दों का प्रयोग करके हम अभ्यास करें। भाववाचकानां योगे तृतीया विभक्तिः। भवन्तः द्रष्टुं शक्नुवन्ति अत्र कोष्ठके केचन शब्दाः सन्ति। एते शब्दाः भाववाचकाः सन्ति। यथा परिश्रमः, सुखम, वेगेन, स्पष्टता, जागरूकता, सुंदरता, दुःखम, प्रीतिः, भक्तिः, आश्चर्यं, कुतूहलम्, आलस्यम् इत्यादयः। एतेषां योगे तृतीया विभक्ति प्रयोगः भवति। यथा गुरवः परिश्रमेण पाठयन्ति। शिक्षक कैसे पढ़ाते हैं? परिश्रम से पढ़ाते हैं। वयं वसामः, वयं सुखेन वसामः। वयं केन वसामः? हम कैसे जीते हैं? हम सुख से जीते हैं। अश्वः वेगेन धावति। अश्वः कथं धावति? अश्वः वेगेन धावति। ताः स्पष्टतया वदन्ति। स्पष्टता, स्पष्टतया। अहं गच्छामि, मैं जाता हूँ। अहम जागरूकतया गच्छामि, मैं जागरूकता से जाता हूँ। तथैव सुंदरता, सुंदरतया, दुःखम, दुःखेन, प्रीतिः, प्रीत्या, भक्तिः, भक्त्या, साश्चर्यम्, आश्चर्येण, कुतूहलं, कुतूहलेन, आलस्यम्, आलस्येन। अर्जुनः आश्चर्येण विश्वरूपं दृष्टवान्। तथैव धैर्यं, धैर्येण, संतोषः, संतोषेण, ईर्ष्या, ईर्ष्यया, बलं, बलेन, पूर्णता, पूर्णतया, जल्पनं, जल्पनेन, सुचारुता, सुचारुतया। इस तरह हम बाकी शब्दों का अभ्यास करें। भवन्तः संतोषेण किं किं कुर्वन्ति इति वदन्तु। यथा अहं संतोषेण पठनं करोमि, अहं संतोषेण भोजनं करोमि। भवन्तः धैर्येण किं किं कुर्वन्ति इत्यपि चिन्तयन्तु। अहं धैर्येण कार्यं करोमि। भवन्तः परिश्रमेण किं किं कुर्वन्ति? अहं परिश्रमेण अभ्यासं करोमि। एवमेव भवन्तः तृतीया विभक्तेः अभ्यासं कुर्वन्तु। धन्यवादः, शुभकामनाः।